अपि तु भविष्यति युष्मदस्मदोः अत्र एकशेषः एवमुत्तरत्र भवन्तः इत्यत्रापि मन्तव्यम्। अत्र यथा युष्मदस्मदोः उक्तं तद्वत् अग्रेपि यथाहं सर्वेश्वरः परमात्मा नित्यः इति नात्र संशयः, तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्याः एव। भवन्तः आत्मानः इत्युक्तत्वात् भवत्प्रमुखाः आत्मानः नाम अर्जुनप्रमुखाः आत्मानः सर्वेपि इत्यर्थः। एवं यथा पूर्वत्र अन्वयः कृतः तद्वदेव अत्रापि भवच्छब्दस्यापि अन्वयः कार्यः। जातु कदापि कालानन्त्यात् पर्वतादीनामिव अतिस्थिराणामपि कदाचिन्नाशः स्यात् उत्प्रेक्षां निवारयतु अपि तु भविष्याम एव न चैव न भविष्यामः। न भविष्यामः इति न चैव चेत् भविष्याम एव। भविष्याम एव इति किमर्थं वक्तव्यं? न भविष्यामः न इत्यनेनैव तद् ज्ञायते खलु इति चेत् जन्म अनन्तकालात् बहुकालात् पूर्वजानां कालात् वयं पर्वतमहीधरसमुद्रादिकं पश्यन्तः एव स्मः। मत्पितामहः अपि दृष्टवान्, मत्पितापि तदपश्यत्। इदानीम् अहमपि इममेव पर्वतं पश्यन् वर्ते। अग्रेपि मत्पुत्रः तदेव पश्यति इत्यत्र संशयो नास्ति। अतः एते स्थिराः पर्वतादयः अपि वर्तन्ते एव खलु नित्यरूपेणैव। न भविष्यामः इति न, अपि तु भविष्यन्त्येव इमे पर्वताः अपि इति भवति खलु इति कदाचित् तद्वत् पर्वतमहीधरादिवत् एव बहुकाल नित्यत्वेन असत्यत्वेन नित्यत्वम् इति मनसि न स्यात्। अतः वदन्ति अपि तु भविष्याम एव। पर्वतमहीधरादिकमपि कदाचित् नाशम् उपयान्ति, परन्तु एषः जीवः आत्मा त्वत्प्रमुखाः इमे सर्वेपि आत्मानः न नश्यन्ति, विनाशं न प्राप्नुवन्ति इत्येतत् स्पष्टयितुमेव अपि तु भविष्याम एव इत्युक्तम्। पश्यन्तु, काल आनन्त्यात्, कालस्तु अनन्तः। अतः पर्वतादीनामिव इव स्थिराणामपि, पर्वतादीनामपि स्थिराणां एतेषां कदाचित् नाशः स्यात् एतेषां, परन्तु जीवानां तु एवं रूपेण नाशः नास्ति। तद्वत् एतेषाम् आनन्त्यम् अधिककालवर्तित्वमेव अत्र आनन्त्यशब्देन उच्यते, नित्यशब्देन उच्यते। इत्याकारिकां तद्विषयक उत्प्रेक्षाम् अत्र निवारयति अपि तु भविष्याम एव। एते कदाचित् पर्वतादीनि इमानि नाशं प्राप्नुवन्ति चेदपि अयं जीवः नाशं न प्राप्नोति, अपि तु भविष्यत्येव। अप्रस्तुतस्वनिर्देशस्य दृष्टान्तार्थतां तत्र अहमिति निर्देशाभिप्रेत सर्वेश्वरत्वसर्वात्मत्वाभ्यां नित्यत्वोपपत्तिं दार्ष्टान्तिके च नित्यत्वसंभावनाञ्च आह यथा इति। तत्र अहम् इत्येव सः परमात्मा श्रीकृष्णः अवदत्। स्वम् इति स्वां न निर्देशं कृतवान्। स्वयं यथा नित्यः तथा त्वमपि एतेपि इति नोक्तवान्, अपि तु अहम् इत्युक्तवान्।
अहम् इत्युक्त्या स्वस्य ईशितृत्वं नाम सर्वेशितृत्वं सर्वेश्वरत्वं यद्वर्तते तत् मनसि निधाय उपपादयति। अतः अप्रस्तुतस्वनिर्देशस्य दृष्टान्तार्थत्वात् प्रस्तुतं स्वनिर्देशः न प्रस्तुतः, दृष्टान्तेपि स्वनिर्देशः न क्रियते यथा इति। तदानीं किं करोति? सर्वेश्वरः इति करोति। तत्र अत्रापि स्वयमिति न करोति। यथा स्वयं नित्यः तथा भवन्तोऽपि इत्यपि न वदति। अहम् इत्यनेन यः सर्वेश्वरः इत्याकारकः अर्थः उपपादितः तमेव अत्र उपपादयति। अतः अहम् इत्यनेन उक्तः अर्थः सर्वेश्वरत्वरूपः इत्याकारकः अस्मत्कृते दृढरूपेण अवगतः भवेत्। अतः दृष्टान्तेपि यत् दार्ष्टान्तिक अनुगुणरूपेण अहम् इत्येतत् दार्ष्टान्तिकं, यथा इत्यनेन दृष्टान्तः यथा सर्वेश्वरः इति। अतः तदनुगुणत्वेन रूपेणैव अत्रापि यथा अहं सर्वेश्वरः नित्यः इति स्फुटरूपेण अत्र भाष्ये तमेव अर्थम् अनूद्य उपपादयति इव उपपादयन्ति। पश्यन्तु, अत्र अहमिति तत्र अहमिति निर्देश अभिप्रेत सर्वेश्वरत्वं सर्वात्मत्वं यद् सर्वात्मत्वाभ्यां नित्यत्व उपपत्तिम् अहं सर्वेश्वरः अतः सर्वेषामपि आत्मा नाम परमात्मा। यद् सर्वेश्वरत्वात् सर्वेश्वरः ईश्वरत्वं कथमिति चेत् सर्वेष्वपि आत्मरूपेण उपस्थाय ईश्वरः अहम् ईशः अभवत्। यत्र क्वापि राजावत् राजभवने उपविश्य अयं जनानाम् ईशः नाभूत्, अपि तु प्रत्येकस्य जीवस्य अन्तर्यामिरूपेण उपस्थाय अयं सर्वेश्वरः अभवत्। अतः सर्वेश्वरत्व सर्वात्मत्वाभ्यां स्वाम् अहम् इत्येवं रूपेण तत्र निर्देशमकरोत् खलु दार्ष्टान्तिके। तदनुगुणत्वेन रूपेणैव तदृष्टान्ते यथा अहं सर्वेश्वरः परमात्मा नित्यः तथा त्वम् एवञ्च एते जनाधिपाश्च नित्याः तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्या एव इति मन्तव्याः इति उपपादयति। दार्ष्टान्तिके च नित्यत्वसंभावनाञ्च आहा दृष्टान्ते दार्ष्टान्तिके च अहम् इति यथा अहं पूर्वम् अहम् इत्यनेन दार्ष्टान्तिकस्थानम्, अयं तु यथा सर्वेश्वरः इति दृष्टान्तः। अतः दार्ष्टान्तिक अनुगुणत्वेन रूपेणैव दृष्टान्तमपि दर्शयति। अत्र सर्वेश्वरः कालत्रयवर्तिनः सर्वस्य अधिपतिः। सर्वस्य अधिपतिः इति चेत् भूतभविष्यद्वर्तमानानां सर्वेषाञ्च अधिपतिः। एवञ्च सर्वस्य आत्मा इति चेत् भूतभविष्यद्वर्तमानानाञ्च सर्वेषाम् आत्मा। यद् सर्वस्य अधिपतिः कथं न कालत्रयवर्ती कथञ्च सर्वेषां नियन्ता केनचित् कदाचित् निरुध्येता इति भावः। अतः परमात्मा इति वक्ति पुनः। यद् सर्वेषां नियन्ता केनचित् कदाचित् निरुध्येता, यद् यस्य कस्यापि निरोधं यदा कदापि अयं कर्तुं समर्थः। एवञ्च तादृशरूपेण अयं सर्वस्यापि ईश्वरः परमात्मा देशकालस्वरूप अनवच्छिन्नव्याप्तिः इति परमात्मपदनिरुक्तिः। अयमात्मा आपलव्याप्तौ व्याप्य विद्यमानः श्रेष्ठः आत्मा परम् आत्मा। व्याप्यवृत्तित्वं राज्ञामपि सम्भवति, सेनाधिपतीनामपि सम्भवति,
शिक्षकस्य कृते अपि स्ववर्ग अन्तर्वर्ति व्याप्यवृत्तित्वं सम्भवति, गुरोः स्वशिष्य अन्तर्वर्तित्वेन रूपेण अन्तर्भूतत्वेन रूपेण व्याप्यवृत्तित्वं सम्भवति, परन्तु अयं परमात्मा तादृशरूपेण व्याप्यवृत्तिः कथमिति चेत् सर्वत्रापि भूत भविष्यद् वर्तमानानां कृते सर्वेषामपि भविष्यति तु पदार्थः एव नास्ति खलु, कथं व्याप्यवृत्तित्वम् इति चेत् भविष्यति यद् वस्तु सम्भवति तस्य कारणभूतं वस्तु यद् वर्तते तत्तु अन्तर्यामिरूपेण वर्तते एव अयम्। अतः कारणेऽपि अन्तर्यामी, कार्येऽपि अन्तर्यामी, भूते विद्यमानेऽपि अन्तर्यामी, भविष्यति यद् भविष्यति वस्तु तस्यापि अन्तर्यामिरूपेण भवति। अतः कालत्रयवर्तिनां सर्वेषां च अयम् अन्तर्यामी देशेन कालेन च व्याप्य वर्तते। अन्यदेशे वर्तते खलु, लोकान्तरे वर्तते खलु चेत् तत्रापि व्याप्य वर्तते। देशकाल अनवच्छिन्नत्वेन रूपेण अस्य परमपुरुषस्य परमात्मनः व्याप्यवृत्तित्वं तदेव परमात्मशब्दः उपपादयति। अतः अत्र अयं सर्वेश्वरः इति पूर्वं यदुक्तमासीत् तदुपादाय तस्मिन् सर्वेश्वरत्वं कीदृशम् इति चेत् सर्वत्र व्याप्यवृत्तित्वेन रूपेण नियन्तृत्वं यद्वर्तते तत्तादृशं सर्वेश्वरत्वम् एतस्मिन् विद्यमानं परमात्मनि इत्येतत् अत्र निगदति इत्यभिप्रायः। तथा च व्याप्तत्वात् व्याप्यैः अस्य न नाशः। अयं व्याप्तः इति चेत् व्याप्यैः पदार्थैः अस्य तु नाशः न सम्भवत्येव। यं व्याप्य भवति सः एतस्य नाशं कर्तुं न प्रभवति इत्यभिप्रायः। व्याप्यस्य नाशः वा व्यापकस्य नाशः? व्याप्यैः व्यापकस्य अस्य परमपुरुषस्य नाशो न भवति इत्यर्थः। कुतः? अयमेव व्याप्तः खलु परमात्मा। अतः व्याप्याः पदार्थाः, व्याप्याः वयम्, अस्माभिः तस्य तु नाशः कथमपि न सम्भवति। सर्वात्मत्वेन सर्वकालवर्तित्वञ्च सिद्धमिति भावः। सर्वेषु आत्मनि भवति, अतः सर्व कालवर्ति, सर्वेष्वपि कालेषु तस्य वृत्तित्वं सम्भवति। नाम कोऽर्थः? अयं जीवः उत्पन्नः एव न, नाम देहसंयोगं प्राप्तवान् एव न, तदानीमपि सः व्याप्य विद्यमानः एव। अतः तस्य तु नित्यत्वं स्फुटम् अवगतं भवति इत्यर्थः। सर्वकालवर्तित्वञ्च सिद्धमिति भावः। ननु यः प्रत्यक्षयोग्ये देहातिरिक्ते जीवेऽपि संशयते स कथं ततो व्यतिरिक्ते अत्यन्त अगोचरे परमात्मनि निस्संशयः स्यात्। उच्यते न ह्यसावर्जुनः पुरुषं शाश्वतं दिव्यं। न ह्यसावर्जुनः पुरुषं शाश्वतं दिव्यम् इत्यादेः स्वयं वक्ता नारद असित देवल व्यासादि परम ऋषि शतवचन विदित परब्रह्मभूत परमपुरुष स्वभावः प्रत्यक्षीकृत पुरंदर लोक सकलास्त्र मंत्र तपः प्रभावादिः निरतिशय गुरुदेवता भक्तिः अस्खलित सकल वर्णाश्रमाचारः धर्मलोप भय विह्वलः देहातिरिक्ताम् आत्मानं ईश्वरञ्च अत्यन्ताय नास्तीति भ्राम्यति। संशयते वा? तत्प्रकार विशेष अनभिज्ञतया एव हि तस्य शोकादिः। ननु पश्यन्तु, देहातिरिक्त आत्मविषये एव तस्य संशयः। संशयस्य सत्वादेव एते सर्वेपि नष्टाः भवन्ति, अहमपि नष्टो भवामि, पुत्रपौत्रादयः नष्टाः भवन्ति, अतः तत्कुले साङ्कर्यादिकं जायते,
तस्य कारणम् अहं भवामि नाम वयं भवामः पाण्डवाः अतः अस्माकं कृते अपि नरकमेव केवलं राज्यसुखलोभार्थं किमर्थम् अस्माभिः एतद्युद्धादिकं कर्तव्यम् इति प्रज्ञावादं सः उपपादनमकरोत् पूर्वं नाम कोऽर्थः देहातिरिक्तम् आत्मानमेव न जानाति अतएव खलु एतादृशः संशयः आयाति अतः तत्रैव संशयो अस्ति अतः तत्रैव संशयो अस्ति चेत् तस्यापि अन्तर्यामिरूपेण विद्यमानः जीवस्यापि अन्तर्यामिरूपेण विद्यमान परमात्मविषये तस्य तु संशयो न भवति वा अतः स्पष्टयन्ति एतत् प्रत्यक्षयोग्ये देहातिरिक्ते जीवेपि प्रत्यक्षयोग्याः एते देहाः तत्रैव आत्मा वर्तते चैतन्यं वर्तते तत्रैव अवगन्तुं न समर्थः तर्हि ततो व्यतिरिक्ते यद्यपि जीवोऽपि अगोचरः देह एव गोचरः प्रत्यक्षभूतः परन्तु तदतिरिक्तरूपेण रूपेण चैतन्यम् अवगन्तुं शक्नुमः कथमपि परन्तु ततोपि अत्यन्त अगोचरे नाम जीवस्यापि अन्तर्यामिरूपेण विद्यमानः परमात्मा स तु सर्वथा इन्द्रियगोचरः नास्त्येव एतत् तादृशरूपे परमात्मनि निस्संशयः अयं कथं न स्यात् यः निस्संशयः स्यात् एतत् निस्संशयः कथं स्यादेषः संशयो भवेदेव खलु एतस्य कृते अतः अहं सर्वेश्वरः इत्येवं रूपेण वदति चेत् सः कथं जानीयात् तद्विषयम् इति कदाचित् पुनरपि संशयः जायेत तदानीम् उच्यते पश्यतु भोः एषः अर्जुनः सामान्यः नास्ति अस्खलितरूपेण गुरूणां सन्निधौ पूर्णरूपेण विद्यायाः अध्ययनमकरोत् तदपि धनुर्विद्यां ब्रह्मविद्यां च अधीतवान् बहुकालं तपस्यादिकं विभिन्न ऋषीणां मध्ये स्थित्वा अकरोत् अस्खलितं तपः निद्रामपि पूर्णरूपेण विजित्य अहोरात्रं परिश्रमम् अकरोत् कृत्वा तस्य साक्षात्कारमपि प्राप्तवान् तादृशः अयम् अर्जुनः सामान्यो नास्ति अतः स्पष्टयन्ति पुरुषं शाश्वतं दिव्यम् इति 10मे अध्याये उच्यते स्वयं इत्यादेः स्वयं वक्ता असो अर्जुनः पुरुषं शाश्वतं दिव्यम् इत्यादेः स्वयं वक्ता यद् नास्तीति भ्राम्यति संशयते वा तत्र अन्वयः असौ अर्जुनः नास्तीति भ्राम्यते संशयते वा संशयो वा भ्रमो वा तस्य कृते नास्ति कीदृशः अयम् अर्जुनः नारदादि देवलव्यासादि परमऋषि शतवचन विदित परब्रह्मभूत पुरुष परमपुरुष स्वभावः विदित परमपुरुष स्वभावः परब्रह्म भूत परमपुरुष स्वभावः अविदित परमपुरुष परब्रह्म भूत स्वभावः नायम् स्वभावेनैव अयं परमपुरुषस्य स्वरूपं ज्ञातवानेव तदपि सामान्यानां वचोभिः न असितः देवलः व्यासः नारदः इत्यादीनां बहूनां परमऋषीणां वचनात् अयं विदितवान् बहुवारं साक्षात् नारदः एव आगत्य उपदेशमकरोत् प्रत्यक्षीकृत पुरन्दरलोक सकलास्त्र मंत्र तपः प्रभावादि पुरन्दरलोको नाम इंद्रलोकः
तल्लोकगत सकल अस्त मंत्र तपः मंत्रः तस्कृते तपः तस्य प्रभावः इत्यादिकं निखिलमपि तेन प्रत्यक्षीकृतं नाम साक्षात्कृतं। तदर्थं बहुकालं तपादिकं कृत्वा तपस्यादिकं कृत्वा तदवगतवानपि। अस्य गुरुदेवता भक्तिः अपि निरतिशया, अतः गुरुदेवस्यापि पूर्णरूपेण आशीर्वादः एतस्य कृते वर्तते। स्ववर्णानुगुणम् आश्रमानुगुणं च यद्यदाचारादिकं कृत्यादिकमासीत् तत्सर्वमपि एषः कुर्वन्नेव आसीत्, कुर्वन्नेव वर्तते इदानीमपि। तत्र कुत्रापि स्खालित्यमपि नास्ति। नित्यनैमित्तिकप्रायश्चित्तादिकं नित्यवैश्वरेवादिकं नित्यसन्ध्यावन्दनादिकं यद्यत् आश्रमोचितं वर्णोचितं च वर्तते तत्सर्वमपि अस्खलितरूपेण कुर्वन् आत्मसाक्षात्कारार्थं कृतप्रयासः अयम्। अस्खलितसकलवर्णाश्रमाचारः। वर्णाश्रमे वर्णे वर्णगत आचारे आश्रमगत आचारे वा एकं वा द्वयं वा त्यक्त्वा यथा इदानीं वयं कुर्मः तद्वत् न, सकलमपि वर्णानुगुणम् आचारादिकम् आश्रमानुगुणम् आचारादिकं सः अनुष्ठानं कुर्वन्नेव आसीत्। कुर्वन्नेव तद्गतान् रहस्यान् सः अवगच्छन्नेव आसीत्। धर्मलोपभयविह्वलः अयं। धर्मलोपो भवति चेत् अन्यत् किमपि तस्मात् भवेत् इति तत्र भीतभीत्या भीतः सन्नेव तत्सर्वमपि अनुष्ठानं कुर्वन् आसीत्। देहातिरिक्तम् आत्मानम् ईश्वरं च आत्यन्ताय नास्तीति न हि भ्राम्यति। ईश्वरः अयम् एवं रूपेण अनुष्ठाननिष्ठापटिष्ठः अयम् अर्जुनः बहूनां ऋषीणां परस्तात् उपदेशादिना अवगत्य विद्यमानः एषः आत्यन्ताय मोक्षाय ईश्वरः अयं परमपुरुषः परमात्मा नास्ति इति न हि भ्राम्यति। भ्रमः तस्य कृते न भवति, संशयोऽपि न स्यादेव। परन्तु अभूत् खलु चेत् तत्प्रकारविशेष अनभिज्ञतया, नाम ईश्वरस्य प्रकारविशेष अनभिज्ञतया केवलं तं जानाति, तत्प्रकारविशेषादिकं सः कथं एतत् सर्वमपि नियमयति, कथं देहातिरिक्तत्वेन रूपेण भूत्वा एतस्य निर्वर्तनादिकं करोति इत्यादि विषये किञ्चित् अनभिज्ञतया एव, तत्कालीन अनभिज्ञतया एव एतस्य कृते तदानीं संशयः समुत्पन्नः। नाम संशयः तत्तादृशानां विदितवेदितव्यानां कृतेपि सम्भवत्येव इत्येतत् अनेन ज्ञायते। सर्वज्ञं परमपुरुषं परमात्मानं विना तद्भिन्नानां सर्वेषां कृते संशयः इत्याकारकः सामान्यः। एवं रूपेण एतस्य कृते समुत्पन्नः एषः संशयः। अतः श्रीकृष्णः उपदेशार्थं प्रवृत्तो भवति। तदाधारेणैव एतस्य कृते शोकः। तत्प्रकारविशेष अनभिज्ञतया एव एतस्य कृते शोकः समुत्पन्नः। तत्प्रकारविशेष ज्ञानं भवति चेत् शोकः अपगच्छति। वयमपि एतस्मात् शरीरात् अहं भिन्नः इति न जानीमो वा? जानीमः एव। अस्मान् सर्वान् अपि नियमयति सः परमपुरुषः अणु रेणु तृण काष्ठपर्यन्तमपि इति वयं न जानीमो वा? जानीमः एव। तथापि वयं प्रत्यहं प्रतिसमयं भ्रान्तः भवामः।
संशयविशिष्टः अपि भवामः। अतः वारं वारं एषः परमात्मा अस्ति उत न इत्येवं रूपेणैव संशयेन बहुत्र वयं चिन्तयामः। एतादृशान् अपराधान् एते कुर्वन्ति, तथापि परमपुरुषः परमात्मा न शिक्षयति वा इत्येवं रूपेण चिन्तयामः। न शिक्षयति, अतः कदाचित् परमात्मा एव न स्यात्। एतावत्पर्यन्तं वयं गच्छामः, दिव्यमङ्गलविग्रहे एव परमपुरुषस्य सान्निध्यं न स्यात् इत्येवं रूपेण चिन्तयामः। तथा संशयः अस्मास्वेव भवति इति चेत्, सामान्यरूपेण भवति अस्मत्कृते इति चेत्, तत्तादृशः अयम् अर्जुनः त्रैलोक्यसाम्राज्य विजयार्थं विद्यमाने युद्धे प्रवृत्तः। शताधिकाः एते भ्रातरः, पुत्राः, पौत्राः, आचार्याः, मातुलाः, कियन्तः असङ्ख्याः। अतः तत्कृते तादृशः संशयः इत्याकारकः तत्प्रकारविशेष अनभिज्ञतया एव अयं संशयः शोकादिः। ततो अयम् ईश्वरं तन्नियाम्यताञ्च सर्वेश्वरत्वादिसिद्धां सामान्यतो मन्यते लोकदृष्ट्या जन्मविनाशादिदर्शनात्। परमपुरुषस्य नियाम्यतां नित्यत्वं ईश्वरत्वं एतत् सर्वमपि सामान्यतो मन्यते। कुतः? लोकदृष्ट्या जन्मादिकं ज्ञायते खलु। अहं जनितः, मत्पुत्रः जनिं प्राप्तवान्, पौत्राः जन्म प्रापुः इत्येवं रूपेण बहुत्र व्यवहारे विद्यमानत्वात् तदाधारेण जन्मविनाशादिदर्शनात् संशयितो भवति। न प्रेत्य संज्ञा अस्ति इत्यादि श्रुत्यर्थ आपातप्रतीत्या। इतः प्रेत्य संज्ञा नास्ति, न प्रेत्य संज्ञा अस्ति। मरणम् इत्याकारकसंज्ञा एव नास्ति। मरणं भवति चेत् अनन्तरं संज्ञा नास्ति, सत्यम्। अहं मृतो भवामि चेत् अनन्तरं मदीयसंज्ञा भवति वा? न भवति। अपि तु आत्मा इत्येव शुद्धरूपेण भवामि। अतः परमात्मनो इत्यादि प्रतीत्या च आपातप्रतीत्या च जीवप्रकारविशेषान् तत्त्वतो न जानाति। जीवप्रकारविशेषाः कथं भवन्ति, अनन्तरम् एतेषां संज्ञा अपगच्छति, शुद्धरूपेण एते तथैव भवन्ति इत्यादिकं न जानाति। अतः एवं रूपेण संशयः समुत्पन्नः। अतः एतादृशसंशये अर्जुनस्य कृते अभवत् खलु इति चेत् तत्र न कश्चित् दोषः भवत्येव बहूनां कृते एतादृशः संशयः। क्षेत्रज्ञाः आत्मानः पश्यन्तु, आत्मानोऽपि नित्या एव इति मन्तव्याः। यथा जीवात् परमात्मनो वैलक्षण्येन, यद्यपि जीवात् परमात्मा विलक्षणः, विलक्षणः अयं परमात्मा यथा नित्यः तथा इमे जीवाः अपि नित्याः। भिन्नरूपेण उक्तत्वात् यथा क्षेत्रज्ञाः तथा परमात्मा, यथा परमात्मा तथा इमे क्षेत्रज्ञाः इत्युक्तत्वात् इमे क्षेत्रज्ञाः परमात्मापेक्षया विलक्षणाः। अहमेव ब्रह्म इत्येवं रूपेण परमपुरुषः एव क्षेत्रज्ञः इत्येवं रूपेण ये परं चिन्तयित्वा उपपादनं कुर्वन्ति, तत्तादृशः अर्थः अत्र अध्यात्मक्षेत्रेपि न भवितुमर्हति। अतः यथा जीवात् परमात्मनो वैलक्षण्येन जीवस्वभावाः तस्मिन् न भवन्ति, नाम परमात्मनि न भवन्ति, तथा जीवेपि परमात्मस्वभावाः न भवन्ति। अतः जीवाः परमात्मानः न भवितुमर्हन्ति। अतः अहं ब्रह्मास्मि इत्यादिना अभेदोपपादनं यत् कुर्वन्ति बहवः केचन पूर्वपक्षिणः,
तत् सर्वथा न योग्यम् इत्यभिप्रायेण तदपि अत्र विशिष्य उपपादयति। तथा क्षेत्राद् विलक्षणत्वेन वक्ष्यमाणेन क्षेत्रगतम् अनित्यत्वादिकं क्षेत्रज्ञाः इति किमर्थम् अकरोत् अवदत् इति चेत् क्षेत्रं भिन्नं क्षेत्रज्ञः भिन्नः इति दर्शयितुं। क्षेत्रम् इत्याकारकत्वम् अचेतनं प्रकृतिः, तस्मात् भिन्नः अयं क्षेत्रज्ञः। अतः क्षेत्रगतम् अनित्यत्वादिकं तन्नियन्तरि जीवे न शङ्कनीयं। जीवे क्षेत्रगत अनित्यत्वादिकम् अपि न शङ्कनीयम्। अतः अयं क्षेत्रज्ञः क्षेत्रादपि भिन्नः जीवः क्षेत्रवत् न, अपि तु परमात्मवत् परमात्मापेक्षयापि भिन्नः अयं क्षेत्रज्ञः जीवः क्षेत्रवदपि न परमात्मवदपि न, परमात्मापेक्षया भिन्नः परन्तु परमात्मसदृशः नित्यः, क्षेत्रवत् अनित्यः न। अतः क्षेत्रज्ञशब्दप्रयोगः तत्र कर्तव्यः आपतितः। एवञ्च क्षेत्रमपि भिन्नं क्षेत्रज्ञोऽपि भिन्नः परमात्मापि भिन्नः। अतः तत्त्वत्रयम् एकमेव तत्त्वम् इत्येवं रूपेण उपपादनं यद्वर्तते तत् असमीचीनं। भवति चेदपि विशिष्टम् एकं चिदचिद्विशिष्टम् एकं क्षेत्रक्षेत्रज्ञविशिष्टं परं ब्रह्म एकम् इत्येवं रूपेण उपपादनं यत् विशिष्टम् अद्वैतम् उपादाय उपपाद्यते तत् अङ्गीकारार्हं। परन्तु एतत् तत्त्वत्रयम् इत्यत्र तु श्रुत्युक्त अर्थ अनुगुणरूपेण उपपादनम् अनिवार्यं। तदपि श्लोकात् श्लोकगतभाष्यात् स्पष्टरूपेण अवगन्तुं शक्यते इति तत् श्रुत्यनुगुणम् अत्र उपपाद्य दर्शयति। तन्नियन्तरि जीवे च तत् न शङ्कनीयम् इति भावः। एवम् अहं सर्वेश्वरस्तावत् अतो वर्तमानात् पूर्वस्मिन् अनादौ कालेन नासम् अपि तु आसम् त्वन्मुखाश्चैते ईशितव्याः क्षेत्रज्ञाः न नासन् अपि तु आसन् अहं च यूयं च सर्वे वयम् अतः परम् अस्मादनन्तरे कालेन चैव न भविष्यामः अपि तु भविष्याम एव। यथाहं सर्वेश्वरः परमात्मा नित्य इति नात्र संशयः तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्या एवेति मन्तव्याः। तदग्रे एवं भगवतः सर्वेश्वरात् इत्यादि भाष्यपङ्क्तिः। एवं भगवतः सर्वेश्वरात् आत्मनां परस्परं च भेदः पारमार्थिकः इति भगवतैवोक्तमिति प्रतीयते। अज्ञानमोहितं प्रतितन्निवृत्तये पारमार्थिकनित्यत्वोपदेशसमये अहं त्वम् इमे सर्वे वयमिति व्यपदेशात् औपाधिकाभेदवादे हि आत्मभेदस्य अतात्विकत्वेन तत्त्वोपदेशसमये भेदनिर्देशो न संगच्छते। भवदुक्तात्मभेदः स्वाभाविकः इति श्रुतिरप्याः। नित्यो नित्यानां चेतनश्चेतनानाम् एको बहूनां यो विदधाति कामान् नित्यानां बहूनां चेतनानां य एको नित्यः चेतनः सः कामान् विदधाति इत्यर्थः। अज्ञानकृतभेददृष्टिवादे तु परमपुरुषस्य पारमार्थिकदृष्टेः निर्विशेषकूटस्थनित्यचैतन्यात्मयाथात्म्यसाक्षात्कारात् निवृत्त अज्ञानतत्कार्यतया अज्ञानकृतभेददर्शनं तन्मूल उपदेशादिव्यवहाराश्च न संगच्छन्ते। अस्तु।
एतद् भाष्यपङ्क्त्यादिकम् अग्रिमवर्गे आलोकयामः। श्रीमते रामानुजाय नमः।